तपलोत भवत् प्रसादात् अम्बोजयो निरसत्वत् किल जीवदेहान् स्तास्तूनि भूरुहमयानि तथा विरक्षाम् जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिराग विकोपभीतिर् अज्ञानवृत्तिमिति पञ्चविदां सृष्ट्वा उद्धामतामसपदार्थविदानदूनस्तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातमुनिं च सनत्कुमारं ते सृष्टिकर्मणि कर्माणि तु तेन नियुज्यमानात् त्वत्पादभक्तिरसिका जगृहर्नुवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि जहाविरिञ्चे त्यादौ रुरोद किल तेन सरुद्रनामा एकादशाह्वत् यतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजव्यरचनाय च सादरं त्वं रुद्राभिसृष्टभयदाकृतिरुद्रसङ्गः सम्पूर्यमाणवोनत्रैवीतचेता मा प्रजासि तपश्चरमङ्गलायेत् आचष्टतं कमलभूर्भवदीरितात्मा तस्यात सर्गनिसर्गस्य मरीचिरात्रे तन्त्राङ्गिरा ऋतुमुनि पुलः पुलस्त्य अङ्गादज्जायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्कितासः धर्मादिकान् विसृजन्नतकर्तमं च वाणीं विधाय विधिरङ्गज गजसङ्कुलोऽभूत् तद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च वीररामतमो विमुञ्चन् वेदान् पुराणि निवहानपि सर्वविद्या कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृत्तिम् अप्राप्नुवं तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमतदेहमजो विभज्य श्रीपुंसभाव मजजन्मनुतदूतम् अभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्दिरोगान् नारायण अखिलगुरो भगवन् नमस्ते।